ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। अथ षोडशोऽध्यायः। श्री भगवान उवाच। श्री भगवान उवाच। अभयं सत्त्वसंशुद्धिः। अभयं सत्त्वसंशुद्धिः। ज्ञानयोगव्यवस्थितिः। ज्ञानयोगव्यवस्थितिः। दानन्दमश्च यज्ञश्च। दानन्दमश्च यज्ञश्च। स्वाध्यायस्तप आर्जवम्। स्वाध्यायस्तप आर्जवम्। श्री भगवान उवाच। अभयं सत्त्वसंशुद्धिः। ज्ञानयोगव्यवस्थितिः। दानन्दमश्च यज्ञश्च। स्वाध्यायस्तप आर्जवम्। अहिंसा सत्यमक्रोधः। अहिंसा सत्यमक्रोधः। त्यागशान्तिरपैशुनम्। त्यागशान्तिरपैशुनम्। दया भूतेष्वलोलुप्त्वम्। दया भूतेष्वलोलुप्त्वम्। मार्दवम् हीरचापलम्। मार्दवम् हीरचापलम्। अहिंसा सत्यमक्रोधः। त्यागशान्तिरपैशुनम्। दया भूतेष्वलोलुप्त्वम्। मार्दवम् हीरचापलम्। तेजः क्षमा धृतिः शौचम्। तेजः क्षमा धृतिः शौचम्। अद्रोहो नातिमानिता। अद्रोहो नातिमानिता। भवन्ति सम्पदं दैवीम्। भवन्ति सम्पदं दैवीम्। अभिजातस्य भारत। अभिजातस्य भारत। तेजः क्षमा धृतिः शौचम्। अद्रोहो नातिमानिता। भवन्ति सम्पदं दैवीम्। अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च। दम्भो दर्पोऽभिमानश्च। क्रोधः पारुष्यमेव च। क्रोधः पारुष्यमेव च। अज्ञानं चाभिजातस्य। अज्ञानं चाभिजातस्य। पार्थ सम्पदमासुरीम्। पार्थ सम्पदमासुरीम्। दम्भो दर्पोऽभिमानश्च। क्रोधः पारुष्यमेव च। अज्ञानं चाभिजातस्य। पार्थ सम्पदमासुरीम्। दैवी सम्पद्विमोक्षाय। दैवी सम्पद्विमोक्षाय। निबन्धायासुरीमता। निबन्धायासुरीमता। मा शुचः सम्पदं दैवीम्। मा शुचः सम्पदं दैवीम्। अभिजातोऽसि पाण्डव। अभिजातोऽसि पाण्डव। दैवी सम्पद्विमोक्षाय। निबन्धायासुरीमता। मा शुचः सम्पदं दैवीम्। अभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन्। द्वौ भूतसर्गौ लोकेऽस्मिन्। दैव आसुर एव च। दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः। दैवो विस्तरशः प्रोक्तः। आसुरं पार्थ मे शृणु। आसुरं पार्थ मे शृणु। द्वौ भूतसर्गौ लोकेऽस्मिन्। दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः। आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च। प्रवृत्तिं च निवृत्तिं च। जना न विदुरासुराः। जना न विदुरासुराः। न शौचन्नापि चाचारः। न शौचन्नापि चाचारः।
न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचन्नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् जगदाहुरनीश्वरम् अपरस्परसम्भूतम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् किमन्यत् कामहैतुकम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् एतान् दृष्टिनवष्टभ्य एतान् दृष्टिनवष्टभ्य नष्टात्मानोऽल्पबुद्धयः नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः प्रभवन्त्युग्रकर्माणः क्षयाय हिताः क्षयाय हिताः एतान् दृष्टिनवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय हिताः काममाश्रित्य दुष्पूरम् काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च चिन्तामपरिमेयाञ्च प्रलयान्ताम् उपाश्रिताः प्रलयान्ताम् उपाश्रिताः कामोपभोगपरमाः कामोपभोगपरमाः एतावद्दिति निश्चिताः एतावद्दिति निश्चिताः चिन्तामपरिमेयाञ्च प्रलयान्ताम् उपाश्रिताः कामोपभोगपरमाः एतावद्दिति निश्चिताः आशापाशशतैर्बद्धाः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् अन्यायेनार्थसञ्चयान् आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इमं प्राप्स्ये मनोरथम् इदमस्तिदमपि मे इदमस्तिदमपि मे भविष्यति पुनर्धनम् भविष्यति पुनर्धनम् इदमद्य मया लब्धम् इमं प्राप्ये मनोरथम् इदमस्तिदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः असौ मया हतः शत्रुः हनिष्ये चापराणपि हनिष्ये चापराणपि ईश्वरोऽहमहं भोगी ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी सिद्धोऽहं बलवान् सुखी
असौ मया हतः शत्रुः हनिष्ये चापराणपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्यो बिजनवानस्मि आद्यो बिजनवानस्मि कोऽन्योऽस्ति सदृशो मया कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः इत्यज्ञानविमोहिताः आद्यो बिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः मोहजालसमावृताः प्रसक्ता कामभोगेषु प्रसक्ता कामभोगेषु पतन्ति नरकेषु च पतन्ति नरकेषु च अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धाः आत्मसम्भाविता स्तब्धाः धनमानमदान्विताः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते यजन्ते नाम यज्ञैस्ते दम्भेना विधिपूर्वकम् दम्भेना विधिपूर्वकम् आत्मसम्भाविता स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेना विधिपूर्वकम् अहंकारं बलं दर्पं अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः कामं क्रोधं च संश्रिताः ममात्मपरदेहेषु ममात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः प्रद्विषन्तोऽभ्यसूयकाः अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः ममात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तान्यहं द्विषतः क्रूरान् तान्यहं द्विषतः क्रूरान् संसारेषु नराधमान् संसारेषु नराधमान् क्षिपां यजस्रमशुभान् क्षिपां यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीष्वेव योनिषु तान्यहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपां यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीन् योनिमापन्नाः आसुरीन् योनिमापन्नाः मूढा जन्मनि जन्मनि मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् ततो यान्त्यधमां गतिम् आसुरीन् योनिमापन्नाः मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदम् त्रिविधं नरकस्येधम् द्वारं नाशनमात्मनः द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् तस्मादेतत्त्रयं त्यजेत् त्रिविधं नरकस्येदम्
द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति पराङ्गतिम् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति पराङ्गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखन्न पराङ्गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखन्न पराङ्गतिम् तस्माच्चास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि तस्माच्चास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि. In the Srimad Bhagavad Gita, in the 18th chapter, Lord Krishna says this, 18:71. Shraddhavananasuyascha Shrinuyadapi yo narah sopi muktas shubhal lokan prapnuyat punya karmanam. Let's see the meaning. The person who has trust in this Shastra and who does not find fault with this Shastra, even if he merely listens to this teaching, let me repeat again, even if he merely listens to this teaching, he also on death would gain the auspicious worlds of those who do good karmas. Which means just listening to the Srimad Bhagavad Gita is a good karma. So, please subscribe to my YouTube channel Gita Reciting at Your Convenience. And more importantly, please like and share this video because you could be instrumental in helping somebody add a good karma in their account somewhere around the world. Hare Krishna.